स्वागतम् अत्र भवताम्। अप्पयदीक्षितेन पूर्वं प्राचीनम् उपमालक्षणं विचारितं समालोचितं च। तेन अग्रे विद्यानाथस्य उपमालक्षणम् उपस्थाप्यते। विद्यानाथः एकः आचार्यः यस्य प्रतापरुद्रयशो भूषणम् अलङ्कारग्रन्थः वर्तते। तत्र विद्यानाथेन उपमायाः लक्षणम् एवं विधीयते। स्वतः सिद्धेन भिन्नेन सम्मतेन च धर्मतः साम्यम् अन्येन वर्ण्यस्य वाच्यं चेद एकदोपमा। स्वतः सिद्धेन भिन्नेन धर्मतः सम्मतेन च अन्येन वर्ण्यस्य एकदा एकस्मिन् वाक्ये वाच्यं यत् साम्यं भवति सादृश्यं यद् भवति तदेव उपमा कथ्यते इति विद्यानाथः प्राह। अस्मिन् लक्षणे अनेकानि पदानि प्रयुक्तानि। तत्र अनेकानि पदानि विशेषणानि सन्ति। तेषां विशेषणानां प्रयोगस्य किं तात्पर्यम्, तेषाम् अभावे च कः दोषः इति अप्पयदीक्षितेन विद्यानाथ मतमेव आश्रित्य विचार्यते। अस्मिन् लक्षणे अन्येन इति पदं प्रयुक्तम्। अन्य शब्देन अत्र अप्राकरणिकः अप्रस्तुतः उपमानरूपः पदार्थः विवक्षितः। वर्ण्यस्य इति पदेन उपमेयं विवक्षितम्। उपमेयं हि प्रकृतं भवति, प्राकरणिकं भवति, तदेव वस्तुतः कविना वर्णनीयं भवति। यदा नायिका काचन वर्ण्यते तदा तस्याः मुखं वर्ण्यते, तो वर्ण्यं तदानीं तस्याः नायिकायाः मुखम् एव भवति। तो वर्ण्य शब्देन अत्र प्राकरणिकम् उपमेयं ग्राह्यम्। अत्र अन्येन इति तृतीयान्तं वर्तते। तस्य तृतीयान्तं विशेषणम् अनेकम् अत्र अस्ति। तत्र प्रथमं विशेषणं वर्तते स्वतः सिद्धेन। अनेन विवक्षितं वर्तते यत् अन्यत् यत् वस्तु वर्तते
अन्यः जः पदार्थः अर्थात उपमानं यत् वर्तते तत् उपमानं स्वयं सिद्धं स्यात्। लोके शास्त्रे च उपमानस्य सत्ता सिद्धा स्यात्, साध्या न स्यात्। तो स्वयं सिद्धं यत् वर्तते उपमानं तेनैव यदि वर्ण्यस्य सादृश्यं वर्ण्यते तदा उपमा भवति। उत्प्रेक्षालंकारे उपमानं स्वयं सिद्धं न भवति, अपितु काल्पनिकं भवति। उत्प्रेक्षायाम् उपमायाः लक्षणस्य अतिव्याप्तिः न भवतु इति स्वतः सिद्धेन इति उपमानस्य विशेषणं दत्तम्। उत्प्रेक्षालंकारे उपमानं कविना कल्पितं भवति, तस्य लोके प्रसिद्धिः न भवति। यथा कुमार संभवे एकम् उदाहरणं वर्तते। बालेन्दुवक्रान्यविकाशभावाद् बभूव पलाशान्यतिलोहितानि सद्यो वसन्तेन समागतानां नखक्षतानीव वनस्थलीनाम्। अत्र वसन्तस्य वर्णनं वर्तते। तत्र बालः यः इन्दुः वर्तते चन्द्रः तद्वत् वक्राणि कुटिलानि रक्तवर्णानि पलाशानि पलाशपुष्पाणि विकसितानि सन्ति। तानि पलाशपुष्पाणि वनस्थलीनां नखक्षतानि इव नखचिह्नानि इव प्रतीयन्ते। वसन्तः नायकः वर्तते, वनस्थल्यः नायिकाः सन्ति। वसन्तेन वनस्थलीषु नखक्षतानि कृतानि। तो वसन्तेन कृतानि यानि सन्ति वनस्थलीनां नखक्षतानि तद्वत् पलाशपुष्पाणि तत्र बभुः शुशुभिरे सुशोभितानि आसन्। अत्र वर्ण्यानि सन्ति, पलाशपुष्पाणि पलाशानि सन्ति। तत्र वनस्थलीनां नखक्षतानां सादृश्यं वर्णितम्। अत्र वसन्तेन कृतानि वनस्थली नखक्षतानि लोकतः सिद्धानि न सन्ति। वसन्तकृतानि वनस्थलीनां यानि नखक्षतानि उपमानानि सन्ति तानि लोकसिद्धानि न सन्ति, स्वतः सिद्धानि न सन्ति। अतः एतादृशां नखक्षतानां वर्णेषु पलाशेषु सादृश्यं यद्यपि वर्णितं तथापि उपमा अत्र न स्वीक्रियते। अत्र उत्प्रेक्षा वर्तते। तो स्वतः सिद्धेन इति उत्प्रेक्षा व्यावृत्ति भवति, उत्प्रेक्षायाः निषेधः भवति।
उत्प्रेक्षायाम अतिव्याप्ति न भवति तत्र उत्प्रेक्षायाम उपमानस्य कविकल्पितत्वेन लोकसिद्धत्वाभावात् उपमानं तत्र कविकल्पितं भवति लोके सिद्धं न भवति यथा अत्र महाकविना कालिदासेन वसन्तेन समागतानां वनस्थलीनां नखक्षतानि कल्पितानि सन्ति अतः कल्पितत्वात् नखक्षतरूपाणाम् उपमानानां लोकतः सिद्धि नास्ति। उत्प्रेक्षातः व्यावृत्तिः स्वतः सिद्धेन इति कथनस्य प्रयोजनं वर्तते। पुनः उक्तं भिन्नेन उपमानेन वर्ण्यस्य सादृश्यम् उपमा। यदि भिन्न पदं न दीयेत तर्हि यत्र स्वेनैव स्वस्य सादृश्यं वर्ण्यते अनन्वयालंकारे तत्र उपमायाः अतिव्याप्तिः स्यात्। चंद्रः चंद्रइवातन्द्रः, तो चंद्रः चंद्र इव वर्तते, तो चंद्र सादृश्यं चंद्रे एव अत्र वर्णितं वर्तते। अत्र उपमेयः यः चंद्रः ततः भिन्नम उपमानं नास्ति, चंद्र एव उपमानं चंद्र एव उपमेयः, तो भिन्नेन इति अनन्वय व्यावृत्तिः अनन्वयालंकारे व्यावृत्तिः न भवति। पुनश्च अन्येन अर्थात उपमानेन अर्थात उपमानस्य विशेषणं दत्तं सम्मतेन। यद उपमानं कवि प्रसिद्ध्या सम्मतं भवेत् कविभिः स्वीकृतं भवेत्। अस्वीकृतम् असम्मतम् उपमानं किं भवति? यत्र कवेः प्रसिद्धि नास्ति, कवि समयस्य कवि सिद्धान्तस्य प्रसिद्धि नास्ति, कवि सिद्धान्ते यः यद् उपमानं न प्रसिद्धम् तत्र उपमायाः अतिव्याप्तिः न भवेत्। यथा कुमुदम् इव मुखम्, अत्र कुमुदम् मुखात् भिन्नं वर्तते, वर्ण्यात् भिन्नं वर्तते। कुमुदस्य सादृश्यम् अत्र मुखे वर्णितम्, इव शब्देन तत् वाच्यं वर्तते, किन्तु मुखस्य उपमानत्वेन कुमुदं कवि समये न प्रसिद्धम्, अतः अत्र न उपमालंकारः। एवं यत्र उपमेयात् उपमानस्य लिंगं भिन्नं भवति, वचनं भिन्नं भवति, एवं प्रमाणादि भिन्नं भवति, तदपि उपमानं सम्मतं नास्ति। यथा हंसीव धवलश्चंद्रः, अत्र चंद्रे पुंस्त्वं वर्तते, हंस्यां स्त्रीत्वं वर्तते। तर्हि चंद्रनिष्ठं यत् लिंगं पुंस्त्वं तद भिन्नं लिंगं हंस्यां वर्तते स्त्रीत्वम्। अतः उपमेयगत लिंग भेदः हंस्याम् अस्ति। धवलः इत्यत्र साधारण धर्मवाचकः अस्ति, किन्तु तत्र लिंग परिवर्तनं
अपेक्षितं भवति चंद्रपक्षे धवलः हंसी पक्षे तु धवला, यथा हंसी धवला भवति तथा चंद्रः धवलः इति अर्थः विवक्षितः भवति। किंतु तथा लिंगं परिवर्त्य अर्थकरणे रसभंगः भवति, यतः कविभिः एतादृशे स्थले शुद्धा निर्दोषा उपमा नांगीक्रियते। एवं सरांसि इव अमलम नभः, तो नभसि एकत्वं वर्तते उपमेये वर्ण्ये सरसुत तु बहुत्वम् अस्ति। एवं कमले यदि बकः स्थितः अस्ति तस्य उपमा यदि ब्रह्मणा दीयते, अतीव महता ब्रह्मणा, एतदपि सादृश्यं बकस्य ब्रह्मणा सादृश्यम, अर्थात बके ब्रह्मणा सादृश्यम उचितम नास्ति। एवं सम्मतेन इति कथनेन यस्मिन् उपमाने कवि प्रसिद्धि नास्ति, लिंग भेदः वचन भेदः वा वर्तते, तत्र दुष्टा या उपमा भवति तस्याः व्यावृत्तिः भवति, शुद्धा एव उपमा अत्र लक्षणीया वर्तते। तदुक्तं सम्मतेन इति सर्वविध दुष्टोपमा व्यावृत्तिः। कवि समय सिद्ध्य भावेन, कवि समयस्य कवि सिद्धान्तस्य सिद्धे प्रसिद्धे अभावेन लिंग वचन भेदादिना यद यद असम्मतं भवति उपमानं तस्य सर्वस्य सम्मत पदेन व्यावर्तनात् व्यावृत्तिः अत्र भवति। अतः सम्मतेन इति पदेन दुष्टोपमायाः व्यावृत्तिः भवति, दुष्टस्य उपमानस्य व्यावृत्तिः भवति। पुनः उक्तं धर्मतः सम्मतेन, धर्मतः साधारण धर्मतः सम्मतं यत् भवति उपमानम् अन्यत्, अनेन श्लेषालंकारस्य व्यावृत्तिः भवति। धर्मपदेन अत्र विद्यानाथः साधारणं गुणं साधारणीं क्रियां च गृह्णाति। उपमायाम् उपमानोपमेययोः गुणरूपः क्रियारूपः वा साधारण धर्मः भवेत्। किंतु यत्र केवलं शब्दरूपम् एव साधारणं भवति तत्र श्लेषः स्वीक्रियते। उच्यते धर्मतः इति श्लेष व्यावृत्तिः, श्लेषे ही यथा श्लेषे सकलकलं पुरम् एतत् जातं सम्प्रति सुधांशु बिंबमिव, सुधांशु बिंबमिव चंद्र बिंबमिव एतत् पुरम् एतत् नगरं जातम्। अत्र वर्ण्यं वर्तते पुरम्, तस्मिन् चंद्रबिंबस्य सादृश्यम् अत्र वर्ण्यते। इव पदेन चंद्रबिंबस्य सादृश्यं नगरे वर्ण्यते। किंतु साधारण धर्मः यत्र गुणक्रियारूपः नास्ति, केवलं सकलकलम् इति शब्दरूपम् एव वर्तते। शब्दः एव साधारणः धर्मः, यतो हि अर्थः उभय पक्षे भिन्नः वर्तते। चंद्रबिंबम
सकलाभिः कलाभिः युक्तं वर्तते। सकलाः कलाः षोडशांशवाः सन्ति, यस्य तत् वर्तते चंद्रबिंबम सुधांशु बिंबम। पूरम कीदृशं वर्तते? तो कलकलैः कोलाहलैः सहितं वर्तते। अतः सकल कलम इति शब्दः एव केवलम् अत्र प्रतीयते। साधारणत्वेन अर्थस्तु भिन्न भिन्नः अस्ति। न अत्र सुधांशौ पुरे च कश्चन गुणक्रियारूपः धर्मः नास्ति। अत्र तु वस्तुतः श्लेषालङ्कारः वर्तते। एतद् विषये अग्रे विशेषरूपेण विचारः भविष्यति। अत्र अप्पय्य दीक्षितः उपमामेव स्वीकरोति इति अन्यत् खण्डनावसरे विचारः करिष्यते। प्राचीनाः रुह्यकादयः उद्भटादयः एतादृशे स्थले श्लेषालङ्कारम् एव स्वीकुर्वन्ति। अत्र श्लेषः एव उपमायाः आभासस्य हेतु भवति। उपमायाः प्रतिभायाः हेतु भवति। अत्र वस्तुतः उपमायाः आभासः वर्तते येषां मते। अत्र उपमा नास्ति, श्लेषालङ्कारः वर्तते। सकलकलम् इत्यत्र श्लेषः वर्तते। एतत् पदम् अर्थद्वयं हि वदति। सकलकला युक्तम् एवं च कोलाहलै सहितम्। अतः अत्र सुधांशु बिंब रूपम अन्यत् अर्थात उपमानं यत् वर्तते तत् गुणक्रिया रूप धर्मेण सम्मतं नास्ति। अतः अत्र श्लेषालंकारे उपमा या लक्षणं न गच्छेत्। तस्मात् कारणात् धर्मतः सम्मतेन इति उक्तं। धर्मतः गुणक्रिया रूप धर्मतः सम्मतं यदि भवति अन्यत् उपमानं तदैव तस्य वर्ण्यमानं सादृश्यम् उपमा भवति। तदेव लिखितं धर्मतः इति श्लेषस्य व्यावृत्तिः। श्लेषे हि सकलकलं पुरमेतत् जातं सम्प्रति सुधांशुबिम्बमिव इत्यादौ शब्द साम्य मात्रम् इव शब्देन उच्यते। सकलकलम् इति शब्द मात्रस्य केवलस्य शब्दस्यैव साम्यम् उच्यते, न तु गुण क्रिया रूप धर्म साम्यम। गुण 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 रूपम क्रिया रूपम च धर्म, अर्थात गुण रूपः क्रिया रूपः जः धर्मः वर्तते तस्य साम्यं नास्ति। अथवा गुण क्रिया गुण रूपम साम्यम क्रिया रूपम साम्यम नास्ति। तो गुण रूपः क्रिया रूपः यः धर्मः तदरूपम साम्यम अथवा तेन धर्मेण प्रयोज्यम साम्यम अत्र नास्ति इति अन्यत् वर्तते। पूर्वमपि उक्तं यत् न्यायमते साधारण धर्मः एव साम्यम सादृश्यम उच्यते। मीमांसादि मते तु सादृश्यम अतिरिक्तः पदार्थः भवति। तन्मते गुण क्रिया रूप धर्म निरूपितं साम्यम इति अर्थः करणीयः भवति इति अन्यत्। धर्मतः कथनस्य प्रयोजनं श्लेषे उपमा अलंकारस्य अतिव्याप्तेः निवारणम्। पुनः उक्तम् अन्येन वर्ण्यस्य। अनेन प्रतिपाद्यते यत् अन्यत् उपमानं वर्तते। लोकसिद्धं यत् उपमानं वर्तते तेन यदि वर्ण्यस्य उपमेयस्य सादृश्यं वर्ण्यते तदेव सादृश्यम् उपमा भवति। किंतु यदा वर्ण्येन अन्यस्य सादृश्यं वर्ण्यते, यथा प्रतीपालंकारे
तत्र उपमा न भवति। यथा मुखम इव चंद्रः, अत्र मुखम वर्णनीयं वर्तते, तेन वर्ण्येन अन्यस्य चंद्रस्य सादृश्यम अत्र वर्णितम्। तो अन्येन वर्ण्यस्य सादृश्यम उपमा वर्तते, न तु वर्ण्येन अन्यस्य सादृश्यम उपमानस्य सादृश्यम उपमा भवति इति कथनस्य प्रयोजनं वर्तते। उपमायाः प्रतीपालंकारे व्याप्ति न भवेत्। प्रतीपालंकारे यत् वर्ण्यं भवति उपमेयं तदेव उपमानत्वेन स्थाप्यते इति पूर्वं प्रतिपादितम्। तर्हि उक्तम् अन्येन वर्ण्यस्य इत्यनेन प्रतीपव्यावृत्तिः, तत्र वर्ण्येन अर्थात प्रकृतेन सह अप्रकृतस्य सादृश्यस्य वर्णनात्, सादृश्य वर्णनात् मुखमिव चंद्र। पुनः अग्रे उक्तम् एकदा इति। एकदा इत्यस्य शाब्दिकः अर्थः एकस्मिन् काले, अर्थात एकस्मिन् वाक्ये एव अन्येन वर्ण्यस्य सादृश्यं वर्ण्यमानम् उपमा भवति। अनेन उपमेयोपमायां लक्षण उपमा लक्षणस्य अतिव्याप्तिः न भवति। यथा खम इव जलम, खम आकाशः, आकाश इव जलम स्वच्छं वर्तते, एवं ज्वलम इव खम जलम इव आकाशः वर्तते नभः, तन्नभः स्वच्छं वर्तते। अत्र उपमेयोपमा अलंकारः स्वीक्रियते। अत्र हि एकदा साम्यं विवक्षितं नास्ति। खमिव जलम, अत्र एतावदेव यदि उच्यते तदा तु उपमा भवति। आकाशस्य सादृश्यम्, आकाशः यः वर्तते स अप्राकरणिकः यदि अस्ति तर्हि तस्य सादृश्यं वर्ण्ये वर्ण्यते, जले वर्ण्यते, तदा उपमा भवति। किंतु पुनः अग्रे उक्तं जलमिव खम्। अत्र तु वर्ण्येन जलेन खस्य सादृश्यं वर्णितम्, आकाशस्य सादृश्यं वर्णितम्। तो एकदा अर्थात एकस्मिन्नेव वाक्ये उपमा भवति। तो उपमेयोपमेय उपमेयोपम उपमेयोपमेय उपमेयोपमाया वर्तते, तत्र उपमा लक्षणस्य व्यावृत्तिः निषेधः एकदा इति पदेन कथ्यते। एवं अग्रे साम्यम् इति वर्तते। साम्यस्य विशेषणं दत्तं वर्तते, वाच्यं साम्यं भवेत्। इवादि पदेन बोध्यं वाच्यमेव साम्यम् उपमालंकारः भवति। अनेन व्यंग्योपमायाः व्यावृत्ति भवति। व्यंग्या उपमा ध्वनि रूपा जा उपमा वर्तते, या अलंकार्य रूपा उपमा वर्तते, अलंकार रूपा उपमा नास्ति, तत्र उपमायाः लक्षणं न गच्छेत्, अतः वाच्यम् इति उक्तम्। तो वाच्यं साम्यम् उपमा वर्तते, न तो व्यंग्यम। व्यंग्यम साम्यम तो ध्वनि ही भवति। यथा पूर्वम् अपि प्रतिपादितं पद्यं वर्तते, किरति प्रकरं गवां प्रकामं सुमनः स्वच्छतरं निधौ कलानां कतिचित् कलयन्ति यत् प्रबोधं कतिचिन्नेति स तत्स्वभाव एव। अस्य श्लोकस्य व्याख्यानं पूर्वमपि विहितम्। तत्र कलानिधिः चन्द्रः वर्तते। स चन्द्रः
स्वगवाम किरणानां प्रकरम समूहम सर्वेषु सुमनःसु पुष्पेषु किरति, किंतु कानिचित् कुमुद रूपाणि पुष्पाणि प्रबोधम आयान्ति और कानिचित् कमलानि यानि सन्ति तानि प्रबोधम न आयान्ति। तत्र कलानिधेः दोषः नास्ति एवं कलानिधेः किरणानां यत् विकिरणं वर्तते, विकरणं वर्तते, तत्र कश्चन भेदः नास्ति। प्रबोधे भेदः भवति, तत्र तत्तत् पदार्थस्य स्वभावः अस्ति। एतद् विषये पूर्वम् उक्तम्। अत्र यदि एवं कल्पना क्रियते यत् कश्चित् गुरुः अस्ति प्रस्तुतः, स सम्यग् रूपेण प्रवचनं करोति, किन्तु केचित् ज्ञानं प्राप्नुवन्ति शिष्याः, केचित् ज्ञानं न प्राप्नुवन्ति। तत्र गुरोः न दोषः। तो गुरोः अत्र कथनं न कृतम्, अप्रकृतस्य चन्द्रस्य वर्णनं कृतम्। तो अत्र अप्रकृतस्य चन्द्रस्य वर्ण्ये गुरौ सादृश्यम् अस्ति, किन्तु तत् इवादिपदेन वाच्यं नास्ति, तद् व्यङ्ग्यं वर्तते। अतः व्यङ्ग्यं सादृश्यम् उपमा नास्ति इति वक्तुमिच्छति विद्यानाथः। यदि प्रसंगः परिवर्त्यते, यत् चन्द्रस्यैव वर्णनं भवति, वर्ण्यः वर्तते चन्द्रः, तर्हि चन्द्रे गुरोः साम्यम्, अन्यस्य उपमानभूतस्य गुरोः साम्यम् अत्र व्यङ्ग्यं भवति। किन्तु अग्रे भवन्तः द्रक्ष्यन्ति यत् अप्पय्य दीक्षितः अत्र उक्तवान् यत् गुरुः एव प्रकृतः वर्तते, चन्द्रः अप्रकृतः वर्तते इति। अतः गुरौ प्रकृते, गुरौ अर्थात प्रकृते तादृशे अध्यापके प्राध्यापके चंद्र सादृश्यं व्यङ्ग्यं भवति। अतः उपमा ध्वनि वर्तते। अयं शब्द शक्ति मूलः, यतो हि नानार्थकाः शब्दाः सन्ति, केचन जे प्रवृत्तिं न सहन्ते। परिवृत्य सहिष्णुत्वं वर्तते केषु केषु शब्देषु, तो कला शब्दे, सुमनः शब्दे एवं गो शब्दे। गो शब्दस्य किरणरूपः अपि अर्थः भवति, गो शब्दस्य वाग्रूपः वचनरूपः अपि अर्थः भवति। सुमनः शब्दस्य अर्थः पुष्पमपि भवति एवं ज्ञाता विद्वान् अपि भवति। एवं विद्यानाथेन उपमायाः यल्लक्षणं प्रतिपादितं, तस्य और तत्र यानि यानि पदानि प्रयुक्तानि, तेषां पदानां प्रयोगस्य किं प्रयोजनम् इति अप्पय्य दीक्षितेन विद्यानाथमतमाश्रित्य विचारितम्। एवं विद्यानाथमते भवति उपमा का तो साम्यम उपमा। कस्य साम्यम उपमा, तो वर्ण्यस्य साम्यम उपमा। कीदृशं साम्यम उपमा, तो वाच्यम साम्यम उपमा। तो केन साम्यम उपमा भवति, तो अन्येन उपमानेन।
उपमानं कीदृशं भवेत् तर्हि स्वतः सिद्धं तद् भवेत्। उपमेयात् वर्ण्यात् तद् भिन्नं भवेत्। एवं गुणक्रियारूप धर्मतः सिद्धं च सम्मतं च भवेत्। पुनश्च तत्साम्यम् एकस्मिन्नेव वाक्ये वर्णितं भवेत्। एवं स्वतः सिद्धेन भिन्नेन सम्मतेन धर्मतः एवं च वाच्यम् एकदा एतावन्ति यानि पदानि सन्ति तेषां पदानाम् अत्र प्रयोगस्य प्रयोजनं प्रतिपादितम्। एवं अप्पय दीक्षितेन विद्यानाथस्य उपमालक्षणस्य अभिप्रायः प्रकटितः। अस्य खण्डनं विद्यानाथस्य उपमालक्षणस्य खण्डनं पुनः अग्रे करिष्यते। अद्य एतावदेवालम्।